ं न प्रथमम् भारती नाम द्वितीयम् च सरस्वती तृतीयम् शारदा देवी चतुर्थम् हम्सवाहना पञ्चमम् जगति ख्यातम् षष्ठम् वागीश्वरी तथा कौमारी सप्तमम् प्रोक्तमष्टमम् ब्रह्मचारिणी नवमम् बुद्धिदात्री च दशमम् वरदायिनी एकादशम् क्षुद्रघण्टा द्वादशम् भुवनेश्वरी ब्राह्मी द्वादशनामानि त्रिसन्ध्यम् यः पठेन्नरः सर्वसिद्धिकरी तस्य प्रसन्ना परमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती श्रीप्रदायै नमः ॐ पद्मनिलयायै नमः ॐ पद्माक्षै नमः ॐ पद्मवक्त्राय नमः ॐ शिवानुजायै नमः ॐ पुस्तकभृते नमः ॐ ज्ञानमुद्रायै नमः वन्दितायै नाम विद्युन्मालायै नमः ॐ वैष्णव्यै नमः ॐ चन्द्रिकायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रलेखाविभूषितायै नमः ॐ सात्र्यै नमः ॐ देव्यै नमः ॐ दिव्यालङ्कारभूषितायै नमः ॐ वाग्देव्यै नमः ॐ वसुधायै नमः ॐ तीव्रायै नमः ॐ महाभक्ति रायै नमः ॐ महाबलायै नमः ॐ भोगदायै नमः ॐ भारत्यै नमः ॐ य नमः ॐ नमः ॐ सुधामूर्त्यै नमः ॐ सुभद्रायै नमः ॐ सुरपूजितायै नमः ॐ सुवासिन्यै नमः ॐ सुनासा विनित्राय नमः ॐ पद्मलोचनाय नमः ॐ विद्यारूपायै नमः ॐ विशालाक्षै नमः ॐ ब्रह्मजाय नमः ॐ म नमः ॐ शुम्भासुरप्रमधिन्यै नमः ॐ शुभदायै नमः ॐ स्वरात्मिकायै नमः ॐ रक्तबीजनिहन्त्र्यै नमः ॐ चामुण्डायै नमः अम्बिकायै नमः ॐ मुण्डकाय प्रहरणाय नमः ॐ धूम्रलोचनमर्धनायै नमः ॐ सर्वदेवस्तुतायै नमः ॐ सौम्यायै नमः नमस्कृतायै नमः ॐ काढरात्यै नमः ॐ कलाधारायै नमः ॐ रूपसौभाग्यदायिन्यै नमः ॐ वाग्देव्यै नमः ॐ वरारो Oh. नमः य विद्याधरसुपूजिताय नमः ॐ श्वेताननाय नमः ॐ नीलभुजायै नमः ॐ चतुर्वर्गफलप्रदायै नमः ॐ चतुरानसाम्रा <Sessly> <Sessly> नमः ॐ रक्तमध्यायै नमः ॐ निरञ्जनायै नमः ॐ हंसासनायै नमः ॐ नीरजङ्घायै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः 妈妈。 चित्रवाग्विज्ञगुरु श्व सरस्वती त्वयम् दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम प्रथमम् भारती नाम द्वितीयम् च सरस्वती तृतीयम् शारदा देवी चतुर्थम् हंसवाहना पञ्चमम् जगति ख्यातम् षष्ठम् वागीश्वरी तथा कौमारी सप्तमम् प्रोक्तमष्टमम् ब्रह्मचारिणी नवमम् बुद्धिदात्री च दशमम् वरदायिनी एकादशम् क्षुद्रघण्टा द्वादशम् भुवनेश्वरी ब्राह्मी द्वादश नामानि त्रिसन्ध्यम् यः पठेन्नरः सर्वसिद्धिकरी तस्य प्रसन्ना परमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती